प्लीज् लैक्स् ओ अथ पितृस्तोत्र अर्चितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितृनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावापृथिवो योश्च तथा नमस्यामि कृताञ्जलिः देवर्षिणां जनेत्रंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य स दादातृन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गनेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निपस्तैवान नमस्यामी पितृनह अग्निशोममयं विश्वं यत एतदशेषतः ये एत तो तेजसी ये चैते सोम सूर्याग्निमूर्त जगत्स्विणा ब्रह्मस्वि तेभ्योखिले्यो योगिभ्य नमो नमो नमस्ते मे प्रसिदंत स्वधाज इति पित्रस्तोत्रसमाप्त ॐ अथ स्वधा स्तोत्र ब्रह्म उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधास्तोत्रं यः समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितृणां प्राणतुल्यात्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्र च श्राद्धादीनां फलप्रदा बहिरमन मनसो गच्छ पितृणाम तुष्टिहेतवे संप्रीतेय द्विजातीनां गृहिणां वृद्धिहेतवे नित्या गुणरूपासी नित्त सूरते आविर्भाव स्थिरो भाव सृष्टो च प्रलयतव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरुपीताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं गोलोके राधिका सखी धृतोरसी स्वधात्मानं व्रतं तेन स्वधा स्मृता इत्थैव स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्य प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति श्रीस्वधास्तोत्रं सम्पूर्ण